वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। उद्यानं पाठस्य नाम किम्? मम उद्यानम् उद्यानविहारः। उद्यानविहारस्य विहारपाठस्य केचित् अभ्यासाः। अत्र चित्रं दृष्ट्वा वदन्तु। चित्रे कति कन्दुकानि सन्ति? चत्वारि कन्दुकानि। चित्रे चत्वारि कन्दुकानि सन्ति। चत्वारि कन्दुकानि। चटकाः त्रयः चटकाः सन्ति। मयूरौ कति मयूराः सन्ति? द्वौ मयूरौ। कति पुस्तकानि? एकं पुस्तकम्। एकम् एव पुस्तकम् अस्ति। कति छात्राः सन्ति? द्वे छात्रे स्तः। द्वे छात्रे स्तः। अथवा अधोलिखितानां संख्याशब्दानां संस्कृतपदानि लिखत। अतः हिंदी भाषायां दत्तः अस्ति 9 9 8 8 11 एकादश 19 चतुर्विंशति 19 not 90 एकोनविंशतिः 5
पञ्च पञ्च 18 अष्टादश अष्टादश 13 त्रयोदश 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 संख्या विषये किञ्चित् पश्यामः। अत्र पश्यतु संख्याः संख्येयाः अपि सन्ति। संख्याः न्यूमरल्स् एकं द्वे अत्र पश्यतु एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः अत्र पश्यतु द्वादश द्वाविंशतिः द्वात्रिंशत् त्रयोदश त्रयोविंशतिः त्रयस्त्रिंशत् कथं त्रयोदशः भवति त्रयः प्लस् दश विसर्गस्य स्थाने उकारादेशः कृत्वा गुणसन्धिः त्रयोदश तद्वदेव त्रयः प्लस् विंशतिः त्रयोविंशतिः त्रयस् प्लस् त्रिंशत् त्रयः प्लस् त्रिंशत् त्रयस्त्रिंशत् विसर्गस्य स्थाने सकारः त्रयस्त्रिंशत् किन्तु चत्वारिंशत् परं त्रि एव त्रिचत्वारिंशत् चतुर्चत्वारिंशत् चतुश्चत्वारिंशत् चतुर्पञ्चाशत् इति त्रयोदश त्रयोविंशतिः त्रयस्त्रिंशत् तद्वदेव अष्टादश अष्टा इति अष्टादश अष्टाविंशतिः अष्टात्रिंशत् किन्तु 48 अष्टचत्वारिंशत् अष्टपञ्चाशत् अष्टषष्टिः अष्टसप्ततिः इति चिन्तयामि वयं सर्वे सम्यक् जानीमः इति 51 to 100 तदपि एकपञ्चाशत् पश्यतु एकपञ्चाशत् 50 पञ्चाशत् एकपञ्चाशत् एकषष्टिः एकसप्ततिः एकाशीतिः अशीतिः एक प्लस् अशीतिः एकाशीतिः इति एक प्लस् नवतिः 90 एकनवतिः द्वि पञ्चाशत् द्विषष्टिः द्विसप्ततिः त्रि अशीतिः त्रयशीतिः सारी अशीतिः द्विशीतिः द्वैशीतिः द्वि प्लस् नवतिः द्विनवतिः त्रिपञ्चाशत् त्रिषष्टिः त्रिसप्ततिः त्रि अशीतिः त्रयशीतिः तद्वदेव त्रिनवतिः चतुःपञ्चाशत् चतुष्षष्टिः चतुःपञ्चाशत् अत्र विसर्गस्य स्थाने प्रकारः भवितुं शक्यते चतुष्षष्टिः चतुस्सप्ततिः चतुरशीतिः चतुरशीतिः चतुर्नवतिः पञ्चपञ्चाशत् 55 पञ्चषष्टिः पञ्चसप्ततिः पञ्चाशीतिः पञ्चनवतिः षट् पञ्चाशत् अत्र षट् टकारस्य स्थाने करि च तेन टकारस्य स्थाने टकारः एव षट् पञ्चाशत् पकारस्तु कर् वर्णः करिपरे षट् पञ्चाशत् एव तद्वदेव षट् षष्टिः षट् सप्ततिः किन्तु अत्र षडशीतिः षट् प्लस् अशीतिः परवर्णः तु स्वरवर्णः अतः षट् षड् करि च न भवति चर्तुं न भवति षडशीतिः षण्णवतिः एतत्तु वयं जानीमः सम्यक् कथं षण्णवतिः भवति वदतु षण्णवतिः अनुनासिकसन्धि अनुनासिकसन्धि कथम् अनुनासिकसन्धिः भवति षट् प्लस् नवतिः
अनुनासिकसन्धिः भवति किन्तु तत् एकम् एतद्विषये एकं सूत्रमपि अस्ति दृष्टवन्तः अनुनासिकसन्धि अनुनासिक यरः अनुनासिके अनुनासिको वा इति सूत्रेण अनुनासिकः भवति न तु यरः अनुनासिके अनुनासिकसन्धिः भवति न तु अनुस्वार अनुनासिकसन्धिः अनन्तरम् अनुनासिकादेशं कृत्वा यरः अनुनासिके अनुनासिको वा षट् प्लस नवतिः षट् टकारः नवतिः अस्ति नकारस्य नकारः नत्वं कथं भवति षट् प्लस नवतिः षट् प्लस नवतिः अनुनासिकसन्धिः तु परः अस्ति किन्तु तत्पूर्वम् एकसूत्रमस्ति न पदान्तात् टोरणाम् ष्टुत्वसन्धिः भवति न पदान्तात् टोः अनाम् अनाम् नाम वर्जयित्वा नाम नवति नगरी इति दृष्टवन्तः किल नाम नवति नगरी एतत् त्रयाणां वर्जयित्वा अन्यस्थाने पदान्त टकाराद् उत्तरस्य स्तोः ष्टुत्वं न भवति इति स्मरन्ति वा न स्मरन्ति न पदान्तात् टोः अनाम् अनाम् इति अस्ति किन्तु अस्मिन् सूत्रे एकं वार्तिकमपि अस्ति नाम केवलं न तु नाम किन्तु नवति नगरी इति अपि वार्तिककारेण तत्र उक्तमस्ति पश्यतु 44 इति चिन्तयामि 84 45 न पदान्तात् 43 42 या पश्यतु अत्र न पदान्तात् टोरणाम् इति सूत्रेण पदान्तवर्गात् परस्य सकारतपरयोः ष्टुत्वं न भवति परन्तु षष्ठीभगवचनस्य नाम प्रत्ययपरे ष्टुत्वम् अवश्यं भवति तदर्थमेव अपवादस्य अपवादरूपेण सूत्रे एव अनामिति उक्तमस्ति नाम वर्जयित्वा किन्तु अत्र एकं वार्तिकमपि अस्ति नवति नगरी कुत्र अस्ति अत्र पश्यतु वार्तिकम् अनाम् नवति नगरीणाम् इति वाच्यम् षट् प्लस नगर्यः षट् प्लस नवतिः षट् प्लस नवतिः जलां जसि जष्टं कृत्वा षड् प्लस नवतिः अनन्तरं ष्टुत्वम् एतत् सूत्रेण ष्टुत्वं भवति अनाम् नाम वर्जयित्वा नाम नवति नगरी वर्जयित्वा सर्वेषां स्थाने ष्टुत्वं न भवति इति उक्तम् अत्र नवतिः अस्ति अतः ष्टुत्वं भवति एव दन्ते नकारस्य स्थाने मूर्धनि नकारः आदेशः अनन्तरम् अनुनासिकसन्धिः यरः अनुनासिक तत्तु विकल्पेन भवति वा इति अस्ति किल अतः षण्णवतिः अथवा षड्नवतिः अपि वक्तुं शक्यते दृष्टमेव सूत्रं षण्णवतिः अथवा षड्नवतिः किल अनन्तरं सप्तपञ्चाशत् सप्त षष्टिः सप्त सप्ततिः सप्ताशीतिः सप्त प्लस अशीतिः सप्ताशीतिः सप्तनवतिः अत्र पश्यतु अष्टपञ्चाशत् अष्ट प्लस पञ्चाशत् अष्टपञ्चाशत् अष्टषष्टिः अष्टसप्ततिः अष्टाशीतिः अष्टनवतिः इति नवपञ्चाशत् नवषष्टिः नवसप्ततिः नवाशीतिः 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 नवनवतिः 99 षष्टिः 60 षष्ट्यब्दपूर्तिः षष्टिः सप्ततिः अशीतिः नवतिः शतम् इदानीम् एतद् वदतु किम् अत्र एतदपि कोऽपि 68 वदतु संस्कृते 68 अष्टषष्टिः
68 अष्टषष्टिः न तु षष्टिः। अष्टषष्टिः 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 एव अष्टषष्टिः 68 पश्यतु 29 कोऽपि नवविंशतिः 29 नवविंशतिः अथवा एकोनत्रिंशत् 30 minus 1 एक ऊन इति -1 ऊन एक ऊन एकोनत्रिंशत् 52 द्विपञ्चाशत् 52 87 सप्ताशीतिः 87 70 सप्ततिः 99 नवतिः नवनवतिः 22 द्वाविंशतिः द्वाविंशतिः न तु द्विविंशतिः द्वाविंशतिः द्वादश द्वाविंशतिः द्वात्रिंशत् द्वित्रिंशत् द्विचत्वारिंशत् पञ्चाशत् द्विषष्टिः इति तद्वदेव त्रयोदश त्रयोविंशतिः त्रयस्त्रिंशत् 38 अष्टात्रिंशत् अत्र अपि पश्यतु 38 अथवा 38 अष्ट अथवा अष्ट अष्टा वा अष्टात्रिंशत् तदपि अत्र पश्यतु अष्टादश अष्टाविंशतिः अष्टात्रिंशत् किन्तु 48 अष्टत्रिंशत् अष्टत्रिंशत् अष्टपञ्चाशत् अष्टषष्टिः अष्टसप्ततिः अष्टाशीतिः अष्टनवतिः इति किन्तु अत्र 18 28 38 अष्टा इति वक्तव्यम् 32 द्वात्रिंशत् द्वात्रिंशत् द्वादश द्वाविंशतिः द्वात्रिंशत् 42 द्विचत्वारिंशत् 13 त्रयोदश 23 त्रयोविंशतितमः पाठः त्रयोविंशतितम श्लोकः अध्यायः इति 33 त्रयस्त्रिंशत् न तु त्रयो कथं त्रयो भवति त्रयः प्लस् त्रिंशत् त्रि इति तकारः अस्ति किल आदिवर्णः कर्वर्णः अतः विसर्गस्य स्थाने सकारादेशो भवति विसर्जनीयस्य सः सूत्रेण त्रयस्त्रिंशत् 12 द्वादश 22 22 द्वाविंशतिः 32 42 द्विचत्वारिंशत् अत्र पश्यतु 10 दश 100 शतं 1000 सहस्रं 10,000 दशसहस्रम् अथवा अयुतं लक्षम् अथवा नियुतं मिलियन 1 million 10 lakhs प्रयुतं
10 million कोटिः 1 crore कोटिः 100 million अर्बुदः महार्बुदः अथवा पद्ममब्जं खर्वः निखर्वः महापद्मं शंकुः महाखर्वः शंकः समुद्रः जलधिः महाशंकः अथवा अन्तः हाः मध्यं महाहः परार्धं दुनं महादुनम् अक्षौहिणी इति 10 power 20 एकः श्लोकः अपि अस्ति एकदशशतसहस्रायुत लक्षप्रयुतकोटय क्रमशः अर्बुदम् अब्जं खर्व निखर्व महापद्म शंकवस्तस्मात् जलदिश्चान्तं मध्यं परार्धम् इति दशगुणोत्तराः संख्यायाः स्थानानां व्यवहारार्थं कृताः पूर्वैः एतावत् व्यवहारार्थं कृताः सन्ति। तत्र पश्यतु 101 वदतु न पश्यतु अत्र 101 एक अधिकशतम् अथवा एक उत्तरशतम् एक प्लस उत्तर एकोत्तर सन्धि कृत्वा एकोत्तरशतम् एकाधिकशतम् अथवा एकोत्तरशतम् 102 द्वि अधिकशतम् द्वि उत्तर 103 त्रि अधिकशतम् त्रयधिकशतम् अथवा त्रयोत्तरशतम् 104 चतुरधिकशतम् 105 पंच अधिकशतम् पंचोत्तर 106 षट् अधिकशतम् अथवा षड् उत्तर न तु षट् किम् उक्तवती भवती भवति षट् उत्तरशतम् षड् एव न तु षट् करि च न भवति षड् एव 6 षडुत्तरशतमेव 107 सप्त अधिकशतम् सप्तोत्तरशतम् 108 अष्टोत्तरशत नामावलिः 109 नवोत्तरशतम् 110 दशोत्तरशतम् 111 एकादश अधिकशतम् एकादशोत्तरशतम् 112 द्वादशाधिकशतम् द्वादशोत्तरशतम् 113 त्रयोदशोत्तरशतम् 114 चतुर्दश चतुर्दशोत्तरशतम् 115 पंचदशाधिकशतम् और पंचदशोत्तरशतम् 116 गणेश जी भवान् वदतु 116 षोडशोत्तरशतम् अथवा षोडशाधिकशतम् सुशीला जी 117 अधिकशतम् और सप्तदशोत्तरशतम् सप्तदशोत्तरशतम् सम्यक् 118 पार्वती जी
अष्टादशाधिकशतम् आर् अष्टादशोत्तरशतम् 119 गणेश जी एक एकोनविंशत् अधिकशतं या एकोनविंशति एकोनविंशति अधिकशतं या एकोनविंशत्यधिकशतम् एकोनविंशत्यधिकशतं सन्धि कृत्वा एन् सन्धि अथवा एकोनविंशति प्लस उत्तर एकोनविंशत्युत्तरशतम् अपि वक्तुं शक्यते एक अथवा 119 एकोनविंशतिः नवदश नवदशाधिकशतम् अथवा नवदशोत्तरशतम् सुशीला जी 120 विंशति अधिकशतम् विंशतिः अधिकशतं तत्तु विंशतिः विंशत्यधिकशतं विंशति प्लस अधिक विंशत्यधिकशतम् अथवा उत्तरशतं विंशत्युत्तरशतं 120 121 गणेश जी वदतु एकविंशति अधिकशतम् आर् एकविंशत्यधिकशतम् एकविंशति उत्तरशतम् एकविंशत्योत्तरशतम् एकविंशत्यधिक एकविंशत्युत्तर गणेश जी 122 द्वाविंशति अधिकशतं या द्वाविंशत्यधिकशतं या द्वाविंशति अधिकशतम् अथवा द्वाविंशत्यधिकशतं तत्तु सन्धिः कृत्वा एव एकरूपमेव न तु अत्र विकल्पः नास्ति द्वाविंशत्यधिकशतम् इति एव वक्तव्यं किन्तु द्वाविंशत्यधिकशतम् इति सन्धि न कृत्वा सन्धिः तु तत्र भवति एव एतदपि समासः एव समासे सन्धिः अवश्यं भवति किल नित्यं समासे द्वाविंशत्यधिकशतम् इति एव वक्तव्यं किन्तु यदि तत्र क्लिष्टं भवति चेत् द्वाविंशति अधिकशतम् इति अपि वक्तुं शक्यते किन्तु तत्र रूपद्वयं नास्ति एतत् रूपं न तद् रूपद्वयं द्वाविंशत्युत्तरशतम् अन्यरूपं द्वाविंशति उत्तरशतं वदतु 123 वदतु 123 गणेशे त्रयोदशविंशति अधिकशतं त्रयोदश तु 13 किल त्रयोविंशति अधिकशतं त्रयोविंशत्यधिकशतम् अथवा त्रयोविंशति उत्तरशतं त्रयोविंशत्युत्तरशतं 123 124 सुशीला जी चतुर्विंशति अधिकशतम् और चतुर्विंशत्यधिकशतम् चतुर्विंशति उत्तरशतम् और चतुर्विंशत्युत्तरशतम् 124 पार्वती 125 न जी 125 पञ्चविंशति अधिकशतम् आर् पञ्चविंशत्यधिकशतं पञ्चविंशत्युत्तरशतम् इति एतावत् कर्तुं शक्यते कृपया गृहपाठरूपेण क्रियताम् 101 125 126 इति 20 पर्यन्तं 129 एकोन 129 एकोनत्रिंशत् 129 एकोनत्रिंशत् अधिक जष्टसन्धिं कृत्वा एकोनत्रिंशत्
एकोनत्रिंशत् प्लस अधिकम् एकोनत्रिंशदधिकम् अथवा एकोनत्रिंशत् प्लस उत्तरम् एकोनत्रिंशदुत्तरम् 129 एतद् वदतु 128 कोऽपि 128 अष्टाविंशत् अधिकशतम् अधिक अधिकशतम् और अष्- अष्टाविंशत् अष्टाविंशत् उत्तरशतम् उत्तरशतम् अष्टाविंशत् तत्रापि अष्टाविंशत् विंशति विंशति अस्ति तत्र कोऽपि दोषः नास्ति विंशत्यधिकविंशत्युत्तर अथवा तत्तु विंशति एव इकारः एव तत्र जष्टं न भवति 130 त्रिंशत् त्रिंशद् इति जष्टं कृत्वा त्रिंशत् अधिक शतम् अथवा त्रिंशद् उत्तर शतम् 131 एकत्रिंशदधिकशतम् अथवा एकत्रिंशत् उत्तरशतम् 132 तु जानीमः द्वात्रिंशत् किल द्वादश द्वाविंशतिः द्वात्रिंशत् अधिकं द्वात्रिंशत् उत्तरं शतम् इति 133 अष्टात्रिंशत् त्रयस्त्रिंशत् अधिकशतम् और त्रयस्त्रिंशत् उत्तरशतम् इदानीं वदतु पार्वतीजी भवत्याः वयः किम् कति वयस्कः भवति वदतु अष्टपञ्चाशत् वयः मम वयः 88 सुशीलायाः पंचषष्टि 65 यस गणेश महोदय मम वयः 17 67 सप्त न तु षोडश षष्टिः सप्तषष्टिः सम्यक् अस्ति 140 तु चत्वारिंशत् जष्टं चत्वारिंशदधिकशतम् अथवा चत्वारिंशदुत्तरशतम् 141 एकचत्वारिंशत् अधिकशतम् और एकचत्वारिंशत् उत्तरशतम् 145 सुशीला जी 145 पञ्चचत्वारिंशत् अधिकशतम् पञ्चचत्वारिंशत् अधिकशतम् पञ्चचत्वारिंशत् उत्तरशतम् उत्तरशतम् 148 गणेश जी अष्टचत्वारिंशत् अधिकशतं या अष्टचत्वारिंशदधिकशतम् चत्वारिंशत् उत्तरशतम् पार्वती जी भवती 155 155 पञ्चपञ्चाशत् अधिकशतम् पञ्चपञ्चाशत् अधिकशतम् अथवा पञ्चपञ्चाशत् उत्तरशतम् 149 एकोनपञ्चाशत् अथवा नवचत्वारिंशत् अतः रूप चतुष्टयम् अस्ति अत्र नव किं नवचत्वारिंशत् अधिक अथवा पञ्चाशत् अधिकशतम् तद्वदेव अत्रापि नवपञ्चाशत् उत्तरशतम्
अथवा एकोन 150 50 152 गणेश महोदय 152 द्वि पञ्चाशदधिकशतं द्विपञ्चाशत् सुशीलाजी Yes, अतः 154 चतुष्पञ्चाशत् अधिकशतं चतुष् न तु चतुष् चतुः चतुष्पञ्चाशत् कथं चतुष् भवति विसर्गस्य परवर्णः पकारः किल पकार चतुष्पञ्चाशत् अधिकशतं चतुःपञ्चाशत् उत्तरशतं उत्तरशतं भवति पार्वतीजी 157 अथवा वदतु सप्त 57 अधिकशतम् आर् 57 उत्तरशतम् एतदपि वदतु 159 नवपञ्चाशत् अधिकशतम् आर् 59 उत्तरशतम् अथवा 59 अधिकशतम् आर् 59 उत्तरशतम् 160 षष्टिः अधिकशतम् षष्टिः न तु षष्टिः तस्य लोपः भवति सुपो धातु प्रातिपदिकयोः लुक् भवति किल समासे षष्टि प्लस् षष्टि अधिकशतम् अथवा षष्ट्युत्तरशतम् गणेश जी 161 एकषष्ट्याधिकशतं सुशीला जी 162 षष्ट्याधिकशतं 163 पार्वती जी त्रयस्तु त्रयस्त्रिंशत् पर्यन्तमेव अनन्तरं 340 350 360 360 उत्तरशतम् 164 it's okay Ganesh ji 164 चतुष्षष्ट्याधिकशतं 165 सुशीला जी 65 166 पार्वती जी 66 167 Ganesh ji 67 168 सुशीला जी 68 169 69 आर् 69 169 170 सप्तति अधिकशतम् एतावत् वक्तुं शक्यते कृपया गृहपाठेन क्रियताम् 179 एकोन किल 180 अथवा 69 अधिकशतं वक्तुं शक्यते 180 अशीतिः अधिकशतं 181 एकाशीतिः अधिकशतं 182 द्विअशीतिः तत्र सन्धिः भवति द्वि प्लस् अ इ प्लस् अ यन्सन्धिं कृत्वा किन्तु वक्तुं क्लिष्टमस्ति 183 184 न तु चतुरेव किल चतुरेव प्रातिपदिकं रेपः चतुरेव समासे किं भवति विभक्तिं लोपं कृत्वा लुक् कृत्वा चतुरेव अवशिष्यते किल समासे
सुपधातु प्रातिपदिकं वयं सम्यक् जानीमः। चतुरेव, चतुर् प्लस् षष्टिः किं भवति? क्षम्यतां, न तु षष्टिः, अशीतिः। चतुर् प्लस् अशीतिः चतुरशी चतुरशी चतुरशीतिः। रेपा प्लस् केवलं मेलनम् एव। 85 पञ्चाशीतिः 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 पञ्चाशीति अधिक शतम् 186 षडाशीतिः शत षड् अधिकशतम् एव सम्यक् उक्तवती। षडशीतिः न तु षडा, षडशीतिः। षड् प्लस् अशीतिः षडशीति अधिक शतम्। षडशीतिः 86 षडशीति अधिक शतम् 187 सप्ताशी सप्ताशीति सम्यक्। सप्ताशीति अधिक शतम् 188 अष्टाशीतिः अष्ट प्लस् अशीतिः अष्टाशीतिः 189 नवाशीतिः अधिकशतम् एकोननवतिः अधिकशतम् 190 नवति अधिक शतम् 191 एकनवतिः अधिकशतम् 182 sorry 192 द्विनवतिः अधिकशतम् 193 त्रिनवतिः अधिकशतम् 194 चतुर्नवत्यधिकशतम् चतुर्नवतिः अधिकशतम् 185 195 पञ्चनवतिः पञ्चनवत्यधिकशतम् 196 षड्नवत्यधिकशतम् षड् वदतु षण्णवति अथवा अधिकशतम् षट्नवति अथवा तदपि भवति किल। विकल्पेन तत्र दृष्टवन्तः किल। षड्नवति अपि वक्तुं शक्यते। षण्णवति अथवा षड्नवति डकारः तृतीयवर्णः। षण्णवति अधिकशतम् 197 सप्तनवत्यधिकशतम् 198 अष्टनवत्यधिकशतम् अधिकशतम् 199 नवनवति अधिकशतम् अथवा एकोनद्विशतम् किल। आर् ऊनद्विशतम् इति वक्ष्यन्ते। ऊन एकोन अथवा ऊन केवलं जस्ट् ऊन एव। ऊनद्विशतम् एकशतं द्विशतं त्रिशतम् इति वक्तुं शक्यते। चतुश्शतं पञ्चशतं षट्शतं सप्तशतं सप्तति सप्तसहस्रं न सप्तशती दुर्गा सप्तशती अस्ति किल। सप्तशती इति सप्तशती अष्टशती अष्टशतं नवशतं सहस्रम्। अत्र एकोनद्विशतम् अथवा ऊनशतम् नवनवति अधिक शतम् 199 अथवा नवनवति उत्तर शतम् 200 द्विशतम् गणेश महोदय 209 नव अधिकद्विशतम् नव अधिकद्विशतम् एक अधिकद्विशतम् द्वि अधिकद्विशतम् त्रि अधिकद्विशतम् चतुरधिकद्विशतम् पञ्चाधिकद्विशतम् षडाधिकद्विशतम् सप्ताधिकद्विशतम् अष्टाधिकद्विशतम् नवाधिकद्विशतम् अस्ति किल। 210 सुशीला जी। शतमधिक 210 दश अधिक द्विशतम् पार्वती जी 222 द्वाविंशदधिकद्विशतम् गणेश महोदय 250 पञ्चाविंशद्विशतम् न
50 250 मया उक्तं 250 किल आम् 250 50 50% न न 50 अधिकशतम् अधिकद्विशतम् 50% न न द्विशतं न तु अधिकशतं द्विशतम् पुनः वदतु 50 अधिकशतम् न न अधिकद्विशतम् 50 अधिक द्विशतं द्विशतं पुनः वदतु 50 अधिकद्विशतं द्विशतं द्विशतं न तु पञ्चाधिक कथं पञ्चाधिक 50 50 50 भवति सन्धिं कृत्वा पार्वतीजी 225 50 सो 50 अधिक 225 250 225 पंचविंशति 55 अधिक द्विशतम् सुशीला जी 55 द्विशतम् 230 त्रिंशत् अधिक द्विशतम् सम्यक् उक्तवती 299 गणेश महोदय 299 ऊनत्रिशतम् एकोनत्रि अथवा अथवा 99 अधिक 99 अधिक द्विशतं 99 उत्तर द्विशतम् एकोनत्रिशतम् ऊनत्रिशतम् इति वक्तुं शक्यते इदानीं पार्वतीजी 399 99 त्रिशतम् अथवा एकोनशतम् अधिक त्रिशतम् चतुश्शतं केवलं 399 400 minus 1 400 minus 1 ऊन अधिक 399 400 minus 1 ऊन चतुश्शतम् एकोनचतुश्शतम् अथवा 99 अधिक त्रिशतम् किल गणेश महोदय भवान् 565 50 अधिक द्विशतम् पंचषष्टि न तु षट् षष्टिः 65 अधिक द्विशतम् न तु 5 500 not द्विशतम् ओके 500 500 सुशीला जी 984 नवशतम् 84 अदृष्ट्वा वदतु चतुरशीति अधिकं नव चतुरशीति अधिक नवशतम् 999 पार्वती जी 99 अधिक नवशतम् 99 999 99 ओके 99 अधिक नवशतम् सम्यक् उक्तवती अथवा एकोनशतम् अधिक एकोनसहस्रमेव ऊनसहस्रम् इदानीम् अत्र पश्यतु 1857 1857 तद्वर्षे
मुख्यवर्षः किल तत्र प्रथम संग्राम War of Independence. रेबल फर्स्ट वार ऑफ वार ऑफ इंडिपेंडेंस 1857 सप्त कृपया अत्र पश्यतु अन्तिमे किं कः का संज्ञा अस्ति 7 सप्त पंच सप्त पंचाशत् अधिक अनन्तरम् 8 कुत्र अस्ति तृतीयस्थाने इत्युक्ते शतस्थाने 17 अधिक 800 800 750 800 एकसहस्रं 750 अधिक 800 उत्तर अथवा 800 अधिक एकसहस्रम् अथवा सहस्रं केवलम् इति वक्तव्यम् अत्र पश्यतु 1874 चतुस्सप्तति अधिक अष्टोत्तर 8 उत्तर 100 सहस्रम् अष्टोत्तर 800 सहस्रम् एकसहस्रम् 1947 चतुश्चत्वारिंशत् अधिक 900 अधिक अथवा उत्तर सहस्रम् एकसहस्रम् सम्यक् अस्ति गणेश महोदय भवान् पठतु अत्र 1857 सप्तपञ्चाशदधिक 800 सुशीलाजी 1874 चतुस्सप्त्याधिक 800 सहस्रम् सप्तति अधिक चतुस्सप्तति अधिक 800 उत्तर सहस्रम् 1947 पार्वती सप्तचत्वारिंशत् अधिक 900 सहस्रम् 1950 गणेश महोदय मा पश्यतु अत्र 50 900 वेरी गुड 50 900 सहस्रम् 1955 सुशीला जी मा पश्यतु अत्र उत्तरम् अस्ति 50 अधिक 900 सहस्रम् पुनः वदतु 50 अधिक 900 सहस्रम् यदि अत्र 2 अस्ति चेत् तर्हि 2,000 55 अधिक 900 1956 पार्वती जी षट्पञ्चाशत् अधिक 900 सहस्रम् गणेश महोदय 1962 द्विषष्ट्याधिक 900 एकसहस्रम् 1971 पार्वती जी क्षम्यतां जी एकनिमिषं स्क्रीन् मध्ये something has happened जी no इदानीं पश्यामि 1971 न 71 मा पश्यतु सम्यक् न शृणोमि महोदय 71 अधिक 900 सहस्रम्
सहस्रं गणेश महोदय 1974 चतुस्सप्तत्यधिक हम्म, नवदशोत्तरसहस्रम् 1990 सुशीला जी न श्रूयते इदानीं हाँ? मम इंटरनेट् मध्ये किम् अभवत् कापि समस्या किम् नौ ओके सुशीला जी भवती वदतु 1990 नवति अधिक हम्म, 900 नवशतं नवत्यधिक नवशतोत्तरसहस्रम् नवति अधिक नवशतोत्तरशतम् इदानीं गणेश महोदय भवान् वदतु भवतः जन्मवर्षं किम् कस्मिन् वर्षे उत्पन्नः भवान् सप्तपञ्चाविंशत् सप्त पुनः सप्त सप्त हा 50 सप्तपञ्चविंशत् सप्तपञ्चाविंशत् पञ्चविंशत् सहस्रं न सप्तपञ्चाशत् अथवा विंशत् सप्तपञ्चाविंशत् सप्त सप्त 57 किल पञ्चशत् सप्तपञ्चाशत् सप्तपञ्चाशत् अधिक एकोन द्विसहस्रम् पुनः एकवारम् एकनिमिषं लिखामि पञ्च सारी सप्त सप्तपञ्चाशत् अधिक पञ्चाशत् अधिक एकोन द्विसहस्रम् सप्तपञ्चाशत् अधिक नव एकोन द्विसहस्रम् वक्तुं शक्यते एकोनद्विसहस्रमपि वक्तुं शक्यते 2000 I mean minus 2019 it means वक्तुं शक्यते तावत् 1 minus 2009 1 minus 2000 will not become 1099 चिन्तयामि चिन्तयामि okay it doesn't become like, yeah 1999 अथवा 1998 it doesn't become in progress. 1999 भवति अत्र no it doesn't become like, yeah तत्तु सप्तपञ्चाशत् अधिक नवशतोत्तर सहस्रम् इति वक्तव्यम् नवशतोत्तर एकोनविंशत् वक्तुं शक्यते एकोनविंशत् किन्तु न तु सहस्रं एकोनविंशति द्विसहस्रं तत्तु यदि नम्बर् अस्ति चेत् संख्या अस्ति चेत् वक्तुं शक्यते किन्तु तत्र न तु सहस्रं सप्तपञ्चाशत् अधिक एकोनविंशतिः न तु एकोनविंशतिः न तु एकोनविंशतिः अपि वक्तुं शक्यते न तदपि न भवति एकोनविंशतिः कथं भवति न भवति सप्तपञ्चाशत् अधिक नवशतोत्तरशतम् इति वक्तुं शक्यते अथवा नवशत अधिकसहस्रं किन्तु द्विसहस्र कथं वक्तुं शक्यते 43 2000 minus 43 त्रिचत्वारिंशत् न द्विसहस्रं वक्तुं शक्यते 43 2000 minus 43 too much चिन्तयामि 1957 yeah 2000 minus 43 त्रिचत्वारिंशत् न द्विसहस्रम् इति वक्तुं शक्यते किन्तु अन्यरूपेण अपि भवति एव चिन्तयामि कथं वक्तव्यम् इति भवती वदतु सुशीलाजी भवत्याः जन्मवर्ष
अष्टपञ्चाशत् अधिक एकनिमिषम् एकनिमिषं लिखामि। अष्ट पञ्चाशत् अधिक नवोत्तर सहस्र 1958 यस् पार्वतीजी पञ्चषड् अधिक पञ्चाशत् पञ्च षडधिक नवशतोत्तर not षड् षष्टि पञ्चषष्टि अधिक नवशतोत्तर सहस्रम् पञ्चषष्टि अधिक नवशतोत्तर सहस्रं पञ्चषष्टि 65 किल अहं वदामि जि वदतु। पञ्चसप्त अधिक नवशतोत्तर सप्तति न तु सप्त पञ्चसप्तति सप्तत्यधिक ओके पञ्चसप्तत्यधिक नवशतोत्तर 75 मम वर्ष 1974 74 चतुस्सप्तति सप्तति अधिक नवशतोत्तर चतुस्सप्तति अधिक नवशतोत्तर चिन्तयामि अन्य किं वदामि अन्यरूपमपि अस्ति अन्यरूपमपि अस्ति वक्तुं शक्यते चिन्तयामि कथं वक्तुम् इति एवम् एतेन क्रमेण न एव सम्यक् 1990 90 अधिक 90 नवशतोत्तर सहस्रं 2000 सहस्र no 1999 इदानीं एकोनद्विसहस्रम् 2000 द्विसहस्रम् अत्रापि द्विसहस्रम् एकोनद्विसहस्रम् एकोनद्विसहस्रम् 1 minus 2000 एकोनद्विसहस्रम् अथवा 99 अधिक नवशतोत्तर सहस्रम् इति वक्तव्यम् एकोनद्विसहस्रम् 2015 एतत् 15 अधिक 15 द्विसहस्रम् 22 द्वाविंशति न तु द्वि 12 द्वाविंशति 32 इति दृष्टं किल पूर्वं 22 अधिक द्विसहस्रम् इदानीं 2024 द्विसहस्रम् विंशति अधिक द्विसहस्रम् इदानीं पश्यतु 10289 89 नव अशीति अधिक द्विशतोत्तर कति सहस्रं सहस्राणि सहस्रं दशसहस्रं नव अशीत्यधिक द्विशतोत्तर दशसहस्रं किल काम्पौण्ड् समासः इदानीं गणेश महोदय भवान् वदतु 1048476 Uh,
76. षट् षट् सप्तति. सप्तति षट् सप्तति अधिक चतुर् अधिक सहस्रं चतुर्शतोत्तर चतुश्शतोत्तर चतुश्शतोत्तर दशसहस्रं दशसहस्रम. सुशीला जी. शतं ओके 400 शतोत्तर 9. 8. Okay. 896. 96. Why 96? 890. 1. एकनवति अधिक एकनवति अधिक 800 शतोत्तर दशशत 800 दशसहस्रम. दशशत भवति जी. नवनवति अधिक शतोत्तर दशसहस्रं 900 दशसहस्रम. अथवा अथवा 19 900 एकोनविंशति. कथं 20 अस्ति? क्षम्यतां 20 कुत्र? एकोनशतं शतं. एकोनशत न न एकोनसहस्र 999. एकोनसहस्र सहस्र अधिक अधिक दशसहस्रं एकोनसहस्रम 1 minus 1000 1000 minus 1 999 अधिक दशसहस्रम. किल? or we can tell like 99 only we can take एकोनशत अधिक वक्तुं शक्यते. नव एकोनशत अधिक नव एकोनशत अधिक सहस्र नवशतोत्तर नवशतोत्तर दशसहस्रं. शतोत्तर दशसहस्रं वक्तुं शक्यते. एकोनशत अधिक एकोनशत 99 अधिक नवशतोत्तर दशसहस्रं वक्तुं शक्यते. सम्यक् अस्ति, किन्तु सुलभतया वक्तुं शक्यते. अग्रिमकक्षायां पश्यामः. इदानीम् उद्यानविषये पश्यामः. उद्यानपाठे अभ्यासः अस्ति. दृष्ट्वा पुनः पश्यामः यदि समयः अस्ति चेत्. नो चेत् अग्रिमकक्षायां पश्यामः. इदानीं वदतु 16 गणेश महोदय संस्कृते अधोलिखिताः संख्याः सम्यक् अस्ति. अत्र उक्तः अस्ति आरोहक्रमेण, किन्तु भवान् संस्कृते वदतु. 16 16. ओ तत्तु संस्कृतमेव. सारी 16 क्षम्यतां, तत्तु संस्कृते एव अस्ति. क्षम्यतां, न आवश्यकं. It's like arranging in the ascending order. संस्कृते वदतु. तदेव उक्तम्. आरोहरूपेण आरोहरूपेण संख्यायाः निर्माणः क्रियताम् इति उक्तः अस्ति. आरोहक्रमेण असेंडिंग ऑर्डर, अवरोहक्रमेण डिसेंडिंग ऑर्डर. आरोहक्रमेण अवरोहक्रमेण. मञ्जूषातः पदानि चित्वा रिक्तस्थानानि पूरयन्तु. वयं डैश पठामः. विद्यालये वयं विद्यालये पठामः. जनाः डैश भ्रमन्ति. उद्यानेषु डैश नौकाः सन्ति. गंगायां नौकाः सन्ति. डैश भ्रमाः गुञ्जन्ति. पुष्पेषु
भ्रमराः पुष्पेषु भ्रमराः कुञ्जन्ति डैश् नृत्यं रमणीयमस्ति बालकयोः बालिकयोः बालिकयोः नृत्यं रमणीयमस्ति डैश् फलानि पक्वानि सन्ति वृक्षेषु वृक्षयोः। फलानि वृक्षयोः अस्ति किल वृक्षयोः अथवा वृक्षेषु कोऽपि कोष्टकेषु दत्तेषु शब्देषु विभक्तिम् उचिता विभक्तिं प्रयुज्य वाक्यानि अत्र पश्य सरोवरे मीनाः सन्ति सरोवरः अस्ति इति प्रातिपदिकं कोष्टके सरोवरे मीनाः सन्ति इति अधिकरण कारकं भवति अतः एव सप्तमी विभक्ति सरोवरे मीनाः सन्ति तद्वत् कच्छपाः भ्रमन्ति तडागे कच्छपाः तडागे इति सैनिकाः सन्ति शिबिरे शिबिरे शिबिरे। शिबिरेषु शिबिरेषु अथवा कैंप शिबिर न तु शिबिर शिबिर इति चिन्तयामि हिंदी भाषायां किन्तु शिबिर इति संस्कृत एव शिबिर यानानि डैश् धावन्ति राजमार्गे मार्गेषु यानानि धावन्ति डैश् रत्नानि सन्ति धरायां रत्नानि सन्ति धरा इति स्त्रीलिङ्गं। तत्र स्त्रीलिङ्ग स्त्रीलिङ्गं धरा इत्युक्ते किम् भूमि धरा इति भूमि भूमि थ्रेड धरति भूमि धरा इति चिन्तयामि थ्रेड थ्रेड धरा इति चिन्तयामि थ्रेड धारा थ्रेड इति चिन्तयामि थ्रेड थ्रेड धरा धरा इति स्त्रीलिङ्गे तन्तु इति चिन्तयामि किन्तु न जानामि धरा इति पश्यतां चिन्तयामि थ्रेड इति धरा अथवा या धरति या कंठे महिलाः धरति किल या महिला ताभ्यां ताभिः या कंठेषु धरन्ति तस्य नाम धरा इति चिन्तयामि इत्युक्ते नेक्लेस् अथवा तन्तु इति किन्तु अमरकोशे भूमिः किमस्ति? अस्ति। भूमिः अस्य वक्तुं शक्यते धरा इति धरति भूमिः धरा धरे अथवा इत्युक्ते धरायाम् अथवा धरासु भूमिः इति अर्थः अस्ति अस्ति वसुधा वसुधरा सम्यक् वसुधरा धरा इति भूमिः भूमौ अथवा धरासु रत्नानि सन्ति छात्राः डैश् प्रयोगं कुर्वन्ति शिलायां प्रयोगशाला इत्युक्ते लेबोरेटरी तत्र किं कुर्वन्ति प्रयोगं कुर्वन्ति पूर्वमपि एकः पाठः अस्ति तदपि यथा अस्मिन् पाठे वयं अस्माभिः अभ्यासः कृतः तद्वत् पाठेषु अपि पाठमपि पठामः अत्र अस्ति प्रयोगशाला इति दृष्ट्वा स्मरामि तत्रापि अस्ति प्रयोगशाला सङ्गणकयन्त्र इति यन्त्रशाला प्रयोगशाला तत्र पश्यतु एतत् गणेश महोदय भवान् पठतु एषः विद्यालयः अत्र छात्राः शिक्षकाः शिक्षिकाः च सन्ति कृपया किञ्चित् अधिकं वदतु चित्रं दृष्ट्वा
सचित्रं कल्पनां कृत्वा अपि वदतु। चित्रं दृष्ट्वा कल्पनां कृत्वा स्वयमेव सचित्रं पाठशाला वर्णनमस्ति। पुनः एकवारं वदतु, किम् उक्तवान्? सचित्रे पाठशालाय सचित्रे सचित्रे चित्रे चित्रे पाठशालाय वर्णनमस्ति। न तु वर्णः, अस्मिन् चित्रे एका पाठशाला अस्ति, द्रष्टुं शक्यते किल? अस्ति। चित्रे न वर्णनं न भवति किल? वाक्येषु वाक्यद्वारा एव तस्य वाक्यैः एव तस्य वर्णनं क्रियते। चित्रे एका पाठशाला अस्ति। चित्रस्य वर्णनं ओके। न एतावत् चित्रे, अस्मिन् चित्रे एका पाठशाला अस्ति। पाठशालायाः समीपे उद्यानं, तत्र हरितवने अस्ति किल, उद्यानं, सस्यानि अथवा उद्यानं कल्पनां कृत्वा पाठशालायाः समीपे उद्यानम् अस्ति। तत् अस्मिन् चित्रे के सन्ति वदतु? अध्यापिकाः छात्राः सन्ति। तिस्रः बालिकाः, तिस्रः बालिकाः, द्वे बालकाः, द्वौ बालकौ त्रयः, न तु त्रीणि। पुल्लिङ्गे त्रयः, स्त्रीलिङ्गे तिस्रः। तिस्रः अध्यापिकाः सन्ति। त्रयः अध्यापकाः, तिस्रः अध्यापिकाः सन्ति चित्रे। पार्वतीजी भवती किञ्चित् अधिकं वदतु। एषः विद्यालयः एषः विद्यालयः अस्ति। तस्य समीपे केचन जनाः तिष्ठन्ति। ते सर्वे अध्यापकत्रयः, अत्र अध्यापकत्रयः, अध्यापिकात्रयः, बालिकात्रयः तथा बालकद्वयम् अस्ति। बालिका किन्तु त्रयः, अत्र अध्यापकत्रयः वा त्रयं? बालिकाद्वयं, बालकद्वयं वा त्रयं वा? द्वयं, बालकद्वयं, बालिकात्रयं, अध्यापकः अपि त्रयः अध्यापकाः, सम्यक्, तिस्रः अध्यापिकाः चित्रे दृश्यन्ते। दृश्यन्ते। पाठशालायाः समीपे किञ्चित् उद्यानं, स्माल् उद्यानम्, इत्युक्ते लघु न तु बृहत्, लघु उद्यानम् अस्ति। उद्यानम् अपि अस्ति। तदेव वक्तव्यम्। कल्पनाशक्ति एतावती एव वा? एकं पुस्तकं अस्ति। कुत्र? अध्यापिकस्य हस्ते। अध्यापिकस्य कथम् अध्यापिकस्य भवति? रमस्य भवति वा? अध्यापिकायाः
अध्यापिकायाः हस्ते सन्ति हस्ते पुस्तकम् अस्ति तत् एकायाः पुस्तकं रक्तवर्णं। एका कथम् एकशब्दस्य ओ एकायाः अध्यापिकायाः हस्ते पुस्तकम् पुस्तकम् अस्ति तत् पुस्तकस्य वर्णं रक्तम् अस्ति। अन्य एकस्याः अध्यापिका क्षम्यतां मया किम् उक्तम् एकायाः उक्तम् एकस्याः अध्यापिकायाः हस्ते पुस्तकमस्ति एकस्याः अध्यापिका हस्ते स्यूतम् अस्ति स्यूतं सुन्दरम् अस्ति। स्यूतः इति स्यूतः सुन्दरः चिन्तयामि स्यूतः पुल्लिङ्गः इति स्यूतं स्यूतः पुल्लिङ्गः इति चिन्तयामि पुल्लिङ्गः चेत् स्यूतः सुन्दरः सुन्दरः अस्ति एकस्याः हस्ते पुस्तकम् अन्यस्याः हस्ते स्यूतः अस्ति। टवल् इत्युक्ते किं महोदय? चद्दर् इति वक्तुं शक्यते चद्दर् चिन्तयामि तदेव संस्कृते अपि टवल् इति पश्यतु कोष्टके प्रोञ्चः इति प्रोञ्चः अध्यापकस्य शोल्डर् बाहु कष्टमस्ति। त्रिषु त्रयः न तथा किन्तु कति अध्यापकाः तत्र धरतौ अध्यापकद्वयं तत्र वक्तुं शक्यते कति अध्यापकाः द्वौ अध्यापकाः अध्यापकयोः कति अध्यापकयोः प्रोञ्चः अस्ति अथवा अध्यापकौ प्रोञ्चं दरतः इति two of them they wear the towel प्रोञ्चं दरतः अथवा अध्यापकद्वयेन प्रोञ्चः अध्यापक प्रोञ्चद्वयम् अस्ति अध्यापकयोः प्रोञ्चद्वयम् अस्ति प्रोञ्चः अस्ति अथवा प्रोञ्चः अस्ति अध्यापकद्वयोः प्रोञ्चः अस्ति एकः अध्यापकः कथं दृश्यते तत्र तस्य पैंट इति किं ट्रौसर् इति तत्तु किं वदामि शुल्क ऊरुक उच्यते ऊरुकं युतक ऊरुक शर्ट ऊरुकम् इत्युक्ते ट्रौसर् दीर्घ ऊरुकम् इति वक्तुं शक्यते लाङ्ग् ट्रौसर् पैंट एकस्य दीर्घ ऊरुकम् अस्ति शर्ट अपि अस्ति शर्ट इत्युक्ते किं युतकं न तु युतकमिति वक्तुं युतकम् एकस्य अध्यापकस्य युतकं दीर्घ ऊरुकमपि अस्ति अथवा एकः अध्यापकः ऊरुकं तथा ऊरुकं युतकं च दीर्घ ऊरुकं युतकं च धरति अन्य कति अध्यापकद्वयं धोती इति किं वेष्टि वेष्टि इति धोती एव धोतीं धरति धरतः अथवा द्वयं धरति अथवा द्वौ अध्यापकौ धोतीं तथा प्रोञ्चं च धरतः सर्वे छात्राः पादत्राणानि धरन्ति यूनिफार्म् अपि यूनिफार्म् इत्युक्ते किं संस्कृते समवस्त्रं समवर्णवस्त्रम् अथवा समवस्त्रं सर्वे छात्राः समवर्णवस्त्रं धरन्ति तिस्र अध्यापकः तदुक्तं
तद् गणेश महोदय उक्तमेव। ते त्रयः अध्यापकाः तिस्रः अध्यापिकाः इति वदतु गणेश महोदय। द्वे अध्यापकः द्वौ नटु द्वे द्वौ sorry. अध्यापकौ। द्वौ अध्यापकौ और अध्यापकौ एका अध्यापिका चक्षुः अपि धरति। एकः सम्यक् एकः कः एकः न तु त्रि एका अध्यापिका एका अध्यापिका द्वौ द्वौ अध्यापकौ अध्यापकौ हम्म। चक्षुः चक्षुः न तु चक्षुः पेक्स् उपनेत्रम् उपनेत्रं उपनेत्रं धरन्ति। धरन्ति। एका अध्यापिका द्वौ अध्यापकौ उपनेत्रं धरन्ति एव च धरन्ति। सम्यक् उक्तवती। ते सामूहिकचित्राय तिष्ठन्ति। सामूहिक सम्यक् एतत् सामूहिक चित्राय स्टाण्ड् फार् भावचित्राय भावचित्राय सामूहिक भावचित्राय चित्रार्थं तिष्ठन्ति पाठशालायाः समीपे ग्रुप फोटो के लिए राइट सामूहिक चित्र ओके सामूहिक भावचित्रार्थं पाठशालायाः समीपे ते सर्वे तिष्ठन्ति। वेरी गुड सी how much we have developed from this small huge समीपे छात्राः समीपे बैग स्यूतः प्रत्येकं छात्राणां हस्ते अथवा पृष्ठे पृष्ठभागे किमस्ति स्यूतम् अस्ति अथवा बालकाः स्यूतं पृष्ठभागे धरन्ति छात्राः किल सम्यक्। सर्वाः हसन्ति वदतु सर्वे हसन्ति सर्वे हसन्ति सर्वे हसन्ति सर्वे चित्रे मुदिताः सन्ति मुदितवदनाः सन्ति। एकः स्वामी अस्ति मुदितवदनानन्द मुदितवदनानन्द हसितवदनं मुदितवदनाः इति वक्तुं शक्यते। मुदितवदनाः सर्वे मुदितवदनाः सन्ति किल सर्वे मुदितवदनाः सन्ति सम्यक् अस्ति। अनन्तरम् एषा सङ्गणयन्त्र प्रयोगशाला अस्ति। सङ्गणक कंप्यूटर यन्त्र मिशिन् इत्युक्ते किं सङ्गणयन्त्र प्रयोगशाला सङ्गणक यन्त्र प्रयोगशाला कंप्यूटर लैब तत्र एतानि सङ्गणकयन्त्राणि अथवा अत्रापि चित्रं दृष्ट्वा पार्वतीजी भवती वदतु स्वयमेव किञ्चित् अपि वदतु। एषा सङ्गणकयन्त्रप्रयोगशाला अस्ति। अत्र एतानि सङ्गणकानि सन्ति। अत्र द्वौ बालकौ सङ्गणकयन्त्रे कार्यं कुर्वन्तौ स्तः अथवा विधिलेखनं कुर्वन्तौ स्तः। विधिलेखनं इस् प्रोग्रामिंग। One more word, new word I can note. विधिलेखनं प्रोग्रामिंग। विधिलेखनं कुर्वन्तौ स्तः किल प्रोग्रामिंग। सङ्गणकयन्त्रे विधिलेखनं कुर्वन्तौ स्तः द्वौ बालकौ। तौ हसन्मुखेन कार्यं कुर्वन्तौ स्तः। वार्तालापमपि कुर्वन्तौ दृश्यते।
विधिलेखनं सक्सेस्फुल् विजयशीलः अस्ति अतः तौ हसन्मुखेन कार्यं कुर्वन्ति पुनः वदतु, न श्रुतवान्, पुनः। विधिलेखनं फलं विधिलेखनफलं सम्यक् अस्ति अतः तौ हसन्मुखौ स्तः। विधिलेखन अथवा विधिलेखनस्य सिद्धिः सक्सेस्फुल्, सफलता इति वक्तुं शक्यते। सफलतां प्राप्तः अथवा प्राप्तः दृश्यते। किमर्थं असित्वा चित्रे असित्वा दृश्यते किल, अतः विधिलेखनस्य सिद्धिः अभवत् इति चिन्तयितुं शक्यते। तद् विधिलेखनं कृतवन्तौ तौ मुदितौ दृश्यते, असन्मुखौ, सम्यक्, असन्तौ मुखौ। वदतु इदानीं लोके सङ्गणकप्रयोगं विना किमपि कार्यं न भवति, जीवनं न चलति, किमपि कार्यं न भवति, सङ्गणक किमपि कार्यं न भवति। यत्र कुत्रापि गच्छतु तत्र सङ्गणकम् अस्ति एव। रैल्वे स्टेशन् अथवा रेलयानं गच्छतु, विमानयानमपि, तत् एर्पोर्ट् अपि गच्छतु, कुत्रापि गच्छतु, सर्वत्रापि सङ्गणकयन्त्रद्वारा एव कार्याणि चलन्ति किल। सङ्गणकयन्त्र विना सर्वत्र दृश्यते, किमपि कार्यं न भवति सर्वत्र। किमर्थम् आधुनिककाले पत्राणां प्रयोगः अधिकं न दृश्यते किल। पेपर् सर्वे सङ्गणकद्वारा एव कार्यं करोति। पत्राणां प्रयोगः अधिकं न भवति, किन्तु अधिकं न भवति, भवति एव किन्तु न भवति, अधिकं न दृश्यते, भवति एव अधिकं न यथा पूर्वं तद्वत्। अत्र आधुनिककाले सर्वे सङ्गणकयन्त्रद्वारा एव गृहे एव सर्वेषु गृहेषु एव सङ्गणकम् अस्ति एव किल। How do you say? Government also gives 111. एकं सङ्गणक सर्वे गवर्नमेंट ददाति, यच्छति, सर्कारः, ओके, अथवा शासनकारः, गवर्नमेंट यः शासनं करोति। प्रतिगृहम् एकैकं सङ्गणकयन्त्रं ददाति। इदानीं गणेश महोदय, भवान् वदतु, किमर्थं भवान् सङ्गणकप्रयोगशालां गत्वा कार्यं करोति? चलनचित्रमपि पश्यामि तदर्थमेव गच्छति भवान् प्रयोगशालां? किमर्थं वीडियो भवतः गृहे एव स्थित्वा किमर्थं न कार्यं करोति? वक्तुं शक्यते मम सङ्गणकयन्त्रं कार्यं न करोति, अतः प्रयोगशालां गत्वा तत्र कार्यं करोमि इति किल। इदानीम् अस्माकं विद्यालयस्य उद्यानविषये दृष्टवन्तः, अधिकं दृष्टवन्तः। पश्यामः। Translation. Shake before use. Each one. अहं न करोमि। Very good. किं वदामि? गणेश महोदय, भवान्। A child had fallen seriously ill and its grandmother was asked to look after it. एकः शिशुः गम्भीररुग्णः अभवत्। तस्य पितामही भवान् प्रेषितवान् किं गणपति अथवा भवतः अनुवादं प्रेषितवान् किं? न पश्यामि। अहमपि न प्रेषितवती महोदय। कृपया प्रेषयतु, दृष्ट्वा
कुत्र अस्ति महोदय परेश महोदय न दृष्टवान् गुरुपूर्णिमा विषये अपि अस्ति किन्तु आम् न अनुवादः प्रेषयतु अहं लिखामि परन्तु अहं न प्रेषयामि प्रेषयतु आम्। अथवा भवान् वदतु सर्वे शृणुमः वदतु अहं वदामि एकः शिशुः गम्भीररुग्णः अभवत् एकः शिशुः गम्भीररुग्णः अभवत् एकः शिशुः रुग्णः अभवत् गम्भीररुग्णः सम्यक् गम्भीर सीरियस्लि अन्यपदमस्ति वा गम्भीररुग्णः अथवा तीव्र तीव्ररुग्णः तीव्रः तीव्ररुग्णः इति वक्तुं तीव्र तस्य रुग्णः अथवा तस्य रुग्णः तीव्रः अभवत् रुग्णः न तत् रुग्णः तस्य व्याधिः रुग्णः व्याधिः तीव्रः आसीत् तीव्ररूपेण व्याधिना पीडितः अभवत् शिशुः एकः शिशुः इति वक्तव्यम् सम्यक् तीव्रः रुग्णः अभवत् वक्तुं शक्यते तीव्ररुग्णः अभवत् एकः शिशुः वदतु तस्य पितामही तस्य पालनार्थं प्रार्थना आसीत् she was given the task its grandmother was asked to look after it she was asked means sa प्रार्थना आसीत् requested she was requested in the sense of request she was asked right आदिष्टवती तत् पृष्टं पुनः वदतु गणेश महोदय तस्य पितामही तस्य पालनार्थं she was asked okay not she asked someone तस्य पितामही वदतु तस्य पितामही तस्य प्रार्थना पालनार्थं करणार्थं किम् asked निवेदिता किं लिखितवान् भवान् पठतु किं I wrote it as प्रार्थना आसीत् प्रार्थना means requested न तु प्रार्थना was requested प्रार्थिता सा प्रार्थिता प्रार्थिता आसीत् she was asked निष्ठा प्रत्ययस्य सा प्रार्थिता आसीत् she was asked प्रार्थिता और प्रार्थता the object of asking is grandmother right she was asked to look after it maybe someone would have asked to look after it I don't know maybe प्रार्थिता आसीत् तस्य what is the पालनार्थं तस्य पालनार्थं सा प्रार्थिता आसीत् कोऽपि by someone she was asked to look after it पालनार्थं is any other word See, I wrote बालस्य पितामही तस्य परिपालनं कर्तुम् आदिष्टवती. it's okay that we will see that परिपालनं I don't want palana some other word look after take care is what poshana not poshana is nourishing paying attention okay pay attention to him take care yeah take care is ityami tasya रक्षा और अभिरक्ष्य rakshanaartham is okay but still more better word shushrusha is better tasya shushrusha is seva tasya shushrushanam शुश्रूषणार्थं तस्य शुश्रूषणार्थं सा प्रार्थिता आसीत् she was asked संरक्षणम् also it's okay samrakshana is all same only what's the difference shushrusha is required take care चिकित्सार्थं no chikitsartham also you can say look after it so shushrusha is to serve to look after anyway whatever it is fine
सा प्रार्थिता आसीत्, दट् इस् इम्पार्टेण्ट्। एकः शिशुः तीव्रः रुग्णः अभवत्, तस्य शुश्रूषार्थं पितामही प्रार्थिता आसीत्। ओके, देन् तस्याः कृते औषधस्य एकं कूपी दत्तमासीत्। एका कूपी, अथवा एका एका कूपी, कूपी कूपीं दत्तमासीत्। दत्ता कूपी दत्ता आसीत्। पुनः वदतु वाक्यं। तस्याः कृते Mhm. औषधस्य एकं कूपी, एका कूपी औषधस्य एका एका कूपी कूपी दत्तमासीत्। दत्ता आसीत्। कूपी इति दत्तं, स्त्रीलिङ्ग। दत्तं। एका कूपी दत्ता आसीत्, तत्कृते फॉर दैट पर्पस, अथवा तस्याः, she was given the एका कूपी दत्ताः आसीत्, she was given. So who was the given? Tasyai, you have to say tasyai, तस्यै एका औषधस्य एका कूपी दत्ता आसीत्, that is better. Okay, tasya krute also is okay, but why I said tasya, because da is the da dhatu, tasya sampradana, so tasyai it is better. Tasyai eka aushadha koopi datta asit. Okay, this is what from here I make out. Okay, I said she was given, she is the recipient of that koopi, right? So Right. therefore it has to be sampradana, therefore I say tasyai. Tasyaha krute means you can say for her. That is, instead of that, tasyai, I think it is better. Okay, anyway. तस्यै एका कूपी दत्तम्, औषध कूपी दत्ता आसीत्। Okay, कूप्यां सूचनापत्रम् आसीत्। very good. सूचनापत्रम् आसीत्। सूचनापत्रे उपयोगात् पूर्वं कम्पयतु सम्यक् इति वाक्यम् अभिलिखितम् आसीत्। अभिलिखितम् आसीत्। बोल्ड लेटर्स। कथं? बोल्ड लेटर्स। Letters stulaksharam, very good. Stulaksharam आसीत्। You will see in Gita stulakshara mudrika, Gita press you will see bold letters for elderly people. Mudra stulaksharena stulakshareihi likitam asit. Okay, तत् निर्देशं पठित्वा पितामही प्रथमं शिशुं कंपितवती। प्रथमं शिशुं कंपितवती, तदनन्तरं अथवा कंपित्वा, प्रथमं शिशुं कंपित्वा, कंपितवती, fine, I'm saying. सा तस्य मात्रं दत्तवती। कंपित्वा कंपितवती अनन्तरं तस्य मात्रं दत्तवती। Instead of matra, aushadhim, maybe small child. Yeah, aushadham. औषधं दत्तवती। Matra means what? Matra is tablet. Matra is dose. In Kannada, matra is tablet. Okay, dose. Tasya, matra, measure. Matra, measure, dose. Okay. Matra, okay. Matra api vaktum shakti. Matra dattavati. Matram dattavati. Matram dattavati. Dose, okay. Then परिणामतः शिशुस्य ज्वरः पुनः आगतः। Oh, शिशु got a relapse. Okay. शिशु पुनः वदतु। परिणामतः शिशुस्य ज्वरः शिशुस्य पठनं नास्ति। शिशोः ज्वरः पुनः आगतः। शिशोः ज्वरः, ओके।
यदा वैद्यः In आगतः consequence, tena you can say simple otherwise. Parinamatah instead of tena. Tena means by that. Simple. तेन You know, we think of something difficult words, right? Tena, simple as one a word. result. As a Parinama. result. Tena, simple. Tena, Shishoho Jwaraha, Punah. Shishoho Jwaraha Punaha Agataha. Agataha. Punaragamanam Shishoho Abhavat Tasya. Jwarasya Punaragamanam Abhavat. Okay. यदा वैद्यः आगतः तदा सः आश्चर्यचकितः अभवत् यत् Ascharchakitah Abhavat. Surprised to find it so seriously. यत् शिशुः गम्भीररूपेण रुग्णः आसीत् तीव्ररूपेण रुग्णः आसीत् To find it so seriously. Okay. सः शिशुस्य पालनं कथं भवति इति विषये अन्वेषणं कृतवान् सः अन्वेषणं कृतवान् कथं सा शिशोः पालनं कृतवती इति details of the nursing and discovered the way in which the old lady. Okay, that's I have to tell. Okay, वदतु. सः आविष्कृतवान् यत् आविष्कृतवान् एग्जाम और इन्वेस्टिगेशन विचारणं कृतवान् विचारणं कृत्वा विचारितवान् सः विचारणं कृत्वा ओके पितामही सूचनपात्रे विद्यमानं निर्देशं न अवगच्छति स्म ओके इति औषधपात्रे पुनः वदतु पितामही सूचनापत्रे विद्यमानं निर्देशं इंस्ट्रक्शन सूचनापत्रे विद्यमानं निर्देशं न अवगच्छति स्म ओके वेरी गुड ओके सः ताम् अवदत् औषधमेव कम्पनीयं यथा न शिशुः औषधस्य एव कम्पनं करणीयं शिशुः इति न शिशुः इति not the child औषध medicine that was to be told that it was medicine to be shaken, not the child. न शिशुः इति औषधकूप्याः एव कम्पनं करणीयं न तु शिशोः कम्पनम् इति उक्तवान् ओके फैन् नीतिः निर्देशाः सर्वदा स्पष्टाः भवितुम् अर्हति निर्देशाः स्पष्टाः अर्हन्ति ओके बट they should give properly direction should be given properly. That's okay. That's one time. That is, we can say that is niti, but another way also niti can be given. Let us see what others say. That being there, people understand it different way also, you can say. Instruction being the same, but people are taking it different way, understand it different way. Instruction is not the same. Upayogam purvam upim kampayatu. That is understood. Oh, okay. Then it is. We see in the books sold. Then what is a bookshop? Why are you a bookshop? We don't ask, right? A book sold means you don't have any books. No, books are sold here. Anyway, okay, okay. Check before you. Fine. Whatever niti you say, that is niti. Okay, fine. Parvati ji. Yeah. Nirdeshaः स्पष्टाः भवितुम् अर्हन्ति, right? Yeah. Okay, fine. कश्चित् शिशुः एकदा गंभीर अथवा तीव्र ज्वरेण रोगपीडितः आसीत् तस्य पोषणकार्याणि मातामह्यै दत्तानि शिशोः औषध्याः कूप्याः उपरि स्थूलाक्षरैः लिखितम् आसीत् यत् सम्यक् कम्पयित्वा उपयोगं करणीयम् इति
एतत् पठित्वा मातामही सम्यक् कम्पयित्वा उपयोगं करणीयम्। ओके। एतत् पठित्वा मातामही शिशुं सम्यक् कम्पयित्वा औषधीं दत्तवती। ततः झटिति शिशोः रोगम् उल्बणम् अभवत्। वैद्यमहाशयः उल्बणं तीव्रम् अभवत्। तीव्रम् आसीत्। ओके। वैद्यमहाशयः शिशोः परिशीलनं कृत्वा आश्चर्यचकितः अभवत्। केन कारणेन एतत् अनर्थम् अभवत् इति कूलङ्कुशेन विचारणं कृतवान्। ततः सः वैद्यः मातामहीम् उक्तवान्, औषध्याः उपयोगपूर्वं कूपीं सम्यक् कम्पयेत्, न तु शिशुम् इति। सम्यक्। वेरी गुड। नेक्स्ट वन सुशीला जी, यू डन। I think I have sent to you. You read. Okay. एकः शिशुः तीव्रम् अस्वस्थः आसीत्। Okay. तस्य पालनं पितामह्या कृतम्। Very good. रुग्णशिशोः तस्याः समीपम् एका औषधकूपी दत्ता। केन औषधकूपी दत्ता। Okay, okay, fine. She was given, not given another. Okay, fine. Okay. पुनः एकवारं पठतु। रुग्णशिशोः तस्याः समीपम् एका औषधकूपी दत्ता। Okay. कूप्याः उपरि उपयोगात् पूर्वं कम्पनं करणीयम् इति वाक्यं लिखितम्। तत् वाक्यं पठित्वा सा शिशु वेगेन कम्पनं कृतवती। तदनन्तरं तेन औषधं दीयते। तदनुसारं शिशुः पुनः अतीव अस्वस्थः। तदनुसारं तेन is better. तेन शिशोः. Okay. तेन not तदनुसारं translation, if you see that's why the dictionary, when you see, you have to look carefully. You cannot take exactly. Anusara means keeping within consequence, is there? But here you can't literate it. Tena is better, simple. Because of that. Tena, okay. Then? Tena शिशुः पुनः अतीव अस्वस्थः आसीत् अभवत्। Okay. यदा विषजः आगतवान् शिशोः तीव्रज्वरं दृष्ट्वा विस्मितः जातः। Very good. वैद्यः पितामहीं पृष्टवान्, कथं शिशोः चिकित्सा कृता इति। कथं शिशोः चिकित्सा कृता। ओके। तया कूपी नामपत्रस्य वचनं दोषसहितम् अवगतम् इति वैद्यः ज्ञातवान्। औषधस्य कम्पनम् एव करणीयं, न तु शिशोः इति वैद्यः उक्तवान्। वेरी गुड। तात्पर्य कोऽपि विषयस्य सम्यक् अवगमनम् आवश्यकम्। पुनः वदतु। कोऽपि विषयस्य सम्यक् अवगमनम् आवश्यकम्। कोऽपि विषयस्य सम्यक् अवगमनं। कोऽपि विशेषस्य अवगमनं सम्यक् अवगमनम् आवश्यकम्। सम्यक् अवगमनम् आवश्यकं कस्यापि अथवा कस्यापि विषयस्य राइट। विषयस्य कस्यापि विषयस्य अवगमनं सम्यक् कर्तव्यम्। ओके, वेरी गुड। सुमति जी, have written? Yes, Ji. I sent you also. Yeah, I'll read that. कश्चित् शिशुः गम्भीररुग्णः आसीत्।
Okay. बालस्य पितामही तस्य परिपालनं कर्तुम् आदिष्टवती. Very good. Okay, that's very nice. Okay, she was ordered. Okay, Yeah. she was asked. Okay. Asked or directed, I thought. Okay, directed. That- Fine. तस्याः कृते औषधस्य कूपी दत्ता यस्य उपरि उपयोगात् पूर्वं कम्पयतु इति शब्दानि बृहत् अक्षरेषु उत्कीर्णानि आसीत्. Utkirna. Yeah. It was imprinted. Okay. तानि शब्दानि पठित्वा सा Hmm. प्रथमं शिशुं तीव्ररूपेण कम्पितवती. ततः तस्य औषधं दत्तवती. परिणामतः बालस्य ज्वरः पुनरावृत्तिः आसीत्. यदा वैद्यः आगतः तदा सः बालकम् एतावत् गम्भीररुग्णतां दृष्ट्वा आश्चर्यचकितः अभवत्. ततः वैद्यः वैद्यः नर्सिंग् विवरणस्य विषये पृष्टवान्. तदा ज्ञातवान् यत् वृद्धा औषधस्य लेबले लिखितानि शब्दानि दुर्बोधं कृतवती. तदा वैद्यः ताम् अवदत् यत् औषधं कम्पनीयं न तु बालकम् इति. So I wrote the title as Brantha Bodha, erroneous understanding. Very good. So become scholarly now, you see. See, in no time people have become scholar now. Very good. No, thank you, Ji. Thank you. It's your persistent. So you have to speak in Sanskritam. Walking is fine, but when you come back to the class, participate in the class. You have to say spontaneously some sentence. Okay, that's very good. Nice. Thank you, Ji. ಧನ್ಯವಾದः ಜಿ. Dhanyavada. Yeah. Purnamada, not over. Okay, this. No. I'm just thanking you for this. Sangamitra ji, you need to do homework. Then only you'll get अहं practice. प्रयत्नं करोमि जि. 1 month sentence a day, कठिनं. weekly once the class. So each day one, right? Okay, other files I have kept it open, but anyway, today we don't have time. And the numbers we'll see again. Next class, we'll continue. Numbers more or the multiplication table, we will learn in the next class. Today I didn't plan actually, so suddenly it came out. Okay, that's I discussed. Okay, so stop here. Guru Purnima, that we will see on Monday. That also. Monday we can read maybe. Monday we can have. Sunday is Guru Purnima. Okay, wish you all happy Guru Purnima. Enjoy. Thank you. Spending on prayers. Om Purnamadah Purnamidam Purnat Purnamadakshate Purnasya Purnamadaya Purnameva Vashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Dhanyavadah धन्यवादः. Antaha Avabodhaha. Dhanyavada, Ji. Ji, you'll be sending that file where you have those numbers. Later, not now. After Okay. Okay. Today's class recording will be there, no? That we can see and okay, again. okay. Yes. Because in No, the I files just there are a got lot to of other see things. Okay. Other things, if you see now, then you will come prepared. I don't want you to come prepared. Okay. The class we will do it. Yes. Dhanyavada. Dhanyawad. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ ಶಿಕ್ಷಕ. Dhanyawad.